महामृत्युञ्जयस्तोत्रम्। श्रीगणेशाय नमः। ॐ श्री महामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप् छन्दः। श्रीमृत्युञ्जयो देवता गौरीशक्तिमां सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकले ऐश्वर्यप्राप्त्यर्थं जपे विनियोगः। अथ ध्यानम्। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लित सर्वाङ्गं नागाभरणभूषितां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। अनन्तमयवयं शान्तं अक्षयमालाधरं हरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लित सर्वाङ्गं नागाभरणभूषितां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। अनन्तमयवयं शान्तं अक्षयमालाधरं हरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवां किं नु मृत्युः करिष्यति।
देवदेवं जगन्नाथं देवे संवृषभध्वजां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति भस्मोदुल्लित सर्वांगां नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति अनन्तमयं शान्तं अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति देवदेवं जगन्नाथं देवे संवृषभध्वजां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति भस्मोदुल्लित सर्वांगां नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति अनन्तमयं शान्तं अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति देवदेवं जगन्नाथं देवे संवृषभध्वजां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति भस्मोदुल्लित सर्वांगां नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति अनन्तमयं शान्तं अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति
ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लित सर्वाङ्गं नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। अनन्तमयवयं शान्तं अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लित सर्वाङ्गं नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। अनन्तमयवयं शान्तं अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लित सर्वाङ्गं नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति।
अनन्तमयीं शान्ताम् अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लितसर्वाङ्गं नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। अनन्तमयीं शान्ताम् अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लितसर्वाङ्गं नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। अनन्तमयीं शान्ताम् अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति।
वामदेवं महादेवां लोकनाथं जगद्गुरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लित सर्वांगं नागाभरणभूषितां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। अनन्तमयं शान्तं अक्षयमालाधरं हरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवां लोकनाथं जगद्गुरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लित सर्वांगं नागाभरणभूषितां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। अनन्तमयं शान्तं अक्षयमालाधरं हरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवां लोकनाथं जगद्गुरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लित सर्वांगं नागाभरणभूषितां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। अनन्तमयं शान्तं अक्षयमालाधरं हरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति।
गंगाधरं शशिधरं शंकरं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लित सर्वांगं नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। अनन्तमयं शान्तं अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लित सर्वांगं नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। अनन्तमयं शान्तं अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति।
भस्मोदुल्लितसर्वाङ्गां नागाभरणभूषितां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। अनन्तमयीं शान्ताम् अक्षयमालाधरं हरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लितसर्वाङ्गां नागाभरणभूषितां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। अनन्तमयीं शान्ताम् अक्षयमालाधरं हरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लितसर्वाङ्गां नागाभरणभूषितां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। अनन्तमयीं शान्ताम् अक्षयमालाधरं हरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शिरसा देवां किं नु मृत्युः करिष्यति।
नीलकण्ठं विरूपाक्षां निर्मलं निलयप्रदां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवां लोकनाथं जगद्गुरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लितसर्वाङ्गां नागाभरणभूषितां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। अनन्तमयवयं शान्तं अक्षयमालाधरं हरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षां चन्दाधृत्कृतशेखरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षां निर्मलं निलयप्रदां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवां लोकनाथं जगद्गुरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लितसर्वाङ्गां नागाभरणभूषितां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। अनन्तमयवयं शान्तं अक्षयमालाधरं हरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षां चन्दाधृत्कृतशेखरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शिरसा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षां निर्मलं निलयप्रदां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवां लोकनाथं जगद्गुरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लितसर्वाङ्गां नागाभरणभूषितां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। अनन्तमयवयं शान्तं अक्षयमालाधरं हरां नमामि शिरसा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शिरसा देवां किं नु मृत्युः करिष्यति।
व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लितसर्वाङ्गं नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। अनन्तमयं शान्तं अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लितसर्वाङ्गं नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। अनन्तमयं शान्तं अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति।
त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लितसर्वाङ्गां नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। अनन्तमयीं शान्तां अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। ॐ रुद्रं पशुपतिं स्थाणु नीलकण्ठं उमापतिं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं कालमूर्ति कालाज्ञं कालनाशनं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामुकुटधारिणां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। भस्मोदुल्लितसर्वाङ्गां नागाभरणभूषितां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। अनन्तमयीं शान्तां अक्षयमालाधरं हरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्दाधृत्कृतशेखरां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनां नमामि शीर्षा देवां किं नु मृत्युः करिष्यति। श्रीमहामृत्युञ्जयस्तोत्रं सम्पूर्णम्।